देवं गामश्वं पुरुषानहम् अश्वपूर्वामृतमध्याम् हस्तिनाद प्रबोधिनी श्रियं देवेमुपः हवये श्रीर्वाम देवीर्जूषताम् तां सोऽस्मितां हिरण्यप्राकाराम् अरद्रां ज्वलन्तीं तृप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामियो हवये श्रियम् चन्द्रां प्रभातां यतसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये आलक्ष्मीर्मे नशितां त्वां वृणे आदित्यवर्णे तपसोदिदातो वनस्पतिस्तव वृक्षोत बिल्वाः तस्य फलानि तपसानुदन्तो मायान्तराच्च माया अलक्ष्मी उपेतु मां देवसखा कीर्तिश्च मन्नासः आविर्भूतो अस्मिन् राष्ट्रे अस्मिन् कीर्तिं वृद्धि ददातु मे श्रुतपिपा साम्लां ज्येष्ठां लक्ष्मीं नाश्याम्यहम् अभूतिं समृद्धिं च सर्वान् निर्दुष्मे ग्रहात् गन्धद्वारां दुराकर्षां नित्यपुष्टां करेश्री ईश्वरेगं सर्वभूतानां तामियो हवये श्रियम् मनसः काममाकुतिं वाचा सत्यमशेमहे पशूनां रूपमन्यस्य मयि श्रियस्त्रियतां यशः कर्दमे प्रजाभूता मयि सम्भवः कर्दम श्रियं वासे मे कुले मातरं पद्ममालिनी आपसृजन्तु सिद्धानि चिक्लितभस्मे गृहे निच देवीं मातरं श्रियं वासे मे कुले अरद्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो ममावः अरद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो ममावः तामम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूत्वं गावो दाश्वोऽश्वान् विन्देयं पुरुषानहम् यस्वचे प्रयत्न भूत्वा जुहुयास्ताच्च मन्वहम् श्रियं पञ्चदर्शं च श्रीकामः सततं जपेत् पद्मार्णे पद्मवरो पद्माक्षे पद्मसंभवे त्वामं भजस् पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनमे दुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रं धनं धान्यं हस्तश्वाजादिवेरथम् प्रजानां कौसि माता आयुष्मन्तं करोतु माम् धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिवर्णं धर्मश्रुते चन्द्रभ्यां लक्ष्मीं ईशान्यां सूर्यभ्यां श्रीमीश्वरे सूर्याग्निवर्णभ्यां चंद्र सूर्याग्निवर्णभ्यां श्री महालक्ष्मी उपास्महे वैनन्तेय सोमं पिबतु वत्रः सोमं धनस्सु सोमिनो वयं ददातु सोमिनी न क्रोधो न माच्छर्यं न लोभो नाश्वामते भवन्ति कृतपुण्यानां भक्तानां श्री सुप्तजपे सुधा वर्षन्तु ते विभावरी दिव अभ्रस्य विद्युता रोहन्तु सर्वविजानस्य ब्रह्मदिशोजहे पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मधरायताक्षे विश्वप्रिये विष्णु मनुकुले त्वत्पात् पद्मं मयि सन्निधत्स्व या सा पद्मसरस्ता विपुलकटतटी पद्मपत्रायताक्षे गम्भीरावर्तनाभिस्तनपर्वणिता शुभ्रवस्त्रोत्रीया लक्ष्मीर्देव्ये गजेन्द्रे मणिकरिखचिते सरिता हेमकुम्भे नित्यं सा पद्महस्ता मम वसतु गृहे